श्रीगणेशाय नमः। श्रीगोस्तोत्रम् क्षीरोदतो यशम्भूता या पुरामृतमन्थने पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च जमदग्नि भरद्वाज वसिष्ठाशितगौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ताश्रीः श्रीवृक्षस्तेन च स्मृतः बीजान्युत्पल्पन्मानां पुनर्जातानि गोमयात् गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका गोमूत्राद् गुग्लुर्जातः सुगन्धिः प्रियदर्शनः आहारः सर्वदेवानां शिवस्य च विशेषतः यद् बीजं जगतः किञ्चित् तद्गेयं क्षीरसम्भवं दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये धृतादमृतमुत्पन्नं देवानां तृप्तिकारणं ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम् एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहं गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वशी भगवान् विष्णुः पश्चाद्धावति नित्यशः गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरा लोके त्वत्सेवाव्रतिनश्यते क्षीरोदतो यशम्भूता या पुरामृतमन्थने पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च जमदग्नि भरद्वाज वसिष्ठाशितगौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ताश्रीः श्रीवृक्षस्तेन च स्मृतः बीजान्युत्पल्पन्मानां पुनर्जातानि गोमयात्
गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका गोमूत्राद् गुग्लुर्जातः सुगन्धिः प्रियदर्शनः आहारः सर्वदेवानां शिवस्य च विशेषतः यद् बीजं जगतः किञ्चित् तद्गेयं क्षीरसम्भवम् दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये धृतादमृतमुत्पन्नं देवानां तृप्तिकारणम् ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम् एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः गोदानां च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम् गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वशी भगवान् विष्णुः पश्चाद्धावति नित्यशः गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरा लोके त्वत्सेवाव्रतिनश्यते तिरोदतो यशम्भूता या पुरामृतमन्थने पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च जमदग्नि भरद्वाज वसिष्ठाश्रितगौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ताश्रीः श्रीवृक्षस्तेन च स्मृतः बीजान्युत्पल्लपद्मानां पुनर्जातानि गोमयात् गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका गोमूत्राद् गुग्लुर्जातः सुगन्धिः प्रियदर्शनः आहारः सर्वदेवानां शिवस्य च विशेषतः यद् बीजं जगतः किञ्चित् तद्गेयं क्षीरसम्भवम् दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये धृतादमृतमुत्पन्नं देवानां तृप्तिकारणम् ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम् एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः
तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः। गोदानां च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः। गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः। गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम्। गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति। अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वसी भगवान् विष्णुः पश्चाद्धावति नित्यशः। गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरा लोके त्वत्सेवाव्रति नश्यति। तिरोदतो यशम्भूता या पुरामृतमन्थने पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः। नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च। जमदग्नि भरद्वाज वसिष्ठाशितगौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः। गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च। गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ताश्रीः श्रीवृक्षस्तेन च स्मृतः। बीजान्युत्पल्लपद्मानां पुनर्जातानि गोमयात् गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका। गोमूत्राद् गुग्लुर्जातः सुगन्धिः प्रियदर्शनः। आहारः सर्वदेवानां शिवस्य च विशेषतः। यद्बीजं जगतः किञ्चित् तद्गेयं क्षीरसम्भवम्। दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये। धृतादमृतमुत्पन्नं देवानां तृप्तिकारणम्। ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम्। एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति। गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः। गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः। अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम्। एषा परम्परा भव्या दुर्लभा सुरभिं विना। प्रत्यक्षदेवता गावो वै लोकमातरः। तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः। गोदानां च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः। गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः। गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम्। गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति। अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वसी भगवान् विष्णुः पश्चाद्धावति नित्यशः। गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरा लोके
तत्सेवाव्रतिनश्यति तिरोदतो यशम्भूता या पुरामृतमन्थने पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च जमदग्नि भरद्वाज वसिष्ठाशितगौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ता श्रीः श्रीवृक्षस्तेन च स्मृतः बीजान्युत्पल्पन्मानां पुनर्जातानि गोमयात् गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका गोमूत्राद् गुग्लुर्जातः सुगन्धिः प्रियदर्शनः आहारः सर्वदेवानां शिवस्य च विशेषतः यद् बीजं जगतः किञ्चित् तद्गेयं क्षीरसम्भवं दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये धृतादमृतमुत्पन्नं देवानां तृप्तिकारणं ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम् एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः गोदानां च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम् गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वशी भगवान् विष्णुः पश्चाद्धावति नित्यशः गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरा लोके तत्सेवाव्रतिनश्यति तिरोदतो यशम्भूता या पुरामृतमन्थने पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च जमदग्नि भरद्वाज वसिष्ठाशितगौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ता श्रीः श्रीवृक्षस्तेन च स्मृतः बीजान्युत्पल्पन्मानां पुनर्जातानि गोमयात् गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका
गोमूत्राद्गुग्लुर्जातः सुगन्धिः प्रियदर्शनः आहारः सर्वदेवानां शिवस्य च विशेषतः यद्बीजं जगतः किञ्चित् तद्ज्ञेयं क्षीरसम्भवं दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये धृतादमृतमुत्पन्नं देवानां तृप्तिकारणं ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम् एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम् गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वशी भगवान् विष्णुः पश्चाद्धावति नित्यशः गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्चते नरा लोके त्वत्सेवाव्रति नश्यति तिरोदतो यशम्भूता या पुरामृतमन्थने पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च जमदग्नि भरद्वाज वसिष्ठाशितगौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ता श्रीः श्रीवृक्षस्तेन च स्मृतः बीजान्युत्पल्लपद्मानां पुनर्जातानि गोमयात् गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका गोमूत्राद्गुग्लुर्जातः सुगन्धिः प्रियदर्शनः आहारः सर्वदेवानां शिवस्य च विशेषतः यद्बीजं जगतः किञ्चित् तद्ज्ञेयं क्षीरसम्भवं दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये धृतादमृतमुत्पन्नं देवानां तृप्तिकारणं ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम् एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः
गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहं गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वसी भगवान् विष्णुः पश्चाद्धावति नित्यशः गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरा लोके त्वत्सेवाव्रतिनश्यते तिरोदतो यशम्भूता या पुरामृतमन्थने पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च जमदग्नि भरद्वाज वसिष्ठाशितगौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ता श्रीः श्रीवृक्षस्तेन च स्मृतः बीजान्युत्पल्पन्मानां पुनर्जातानि गोमयात् गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका गोमूत्राद् गुग्लुर्जातः सुगन्धिः प्रियदर्शनः आहारः सर्वदेवानां शिवस्य च विशेषतः यद्बीजं जगतः किञ्चित् तद्गेयं क्षीरसम्भवं दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये धृतादमृतमुत्पन्नं देवानां तृप्तिकारणं ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम् एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहं गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वसी भगवान् विष्णुः पश्चाद्धावति नित्यशः गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरा लोके त्वत्सेवाव्रतिनश्यते तिरोदतो यशम्भूता या पुरामृतमन्थने
पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च जमदग्नि भरद्वाज वसिष्ठाश्रित गौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ताश्रीः श्रीवृक्षस्तेन च स्मृतः बीजान्युत्पल्पन्मानां पुनर्जातानि गोमयात् गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका गोमूत्राद् गुग्लुर्जातः सुगन्धिः प्रियदर्शनः आहारः सर्वदेवानां शिवस्य च विशेषतः यद्बीजं जगतः किञ्चित् तद्गेयं क्षीरसम्भवं दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये धृतादमृतमुत्पन्नं देवानां तृप्तिकारणं ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम् एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम् गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वशी भगवान् विष्णुः पश्चाद्धावति नित्यशः गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्चते नरा लोके त्वत्सेवाव्रति नश्यति तिरोदतो यशम्भूता या पुरामृतमन्थने पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च जमदग्नि भरद्वाज वसिष्ठाश्रित गौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ताश्रीः श्रीवृक्षस्तेन च स्मृतः बीजान्युत्पल्पन्मानां पुनर्जातानि गोमयात् गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका गोमूत्राद् गुग्लुर्जातः सुगन्धिः प्रियदर्शनः आहारः सर्वदेवानां
शिवस्य च विशेषतः यद्बीजं जगतः किञ्चित् तद्ज्ञेयं क्षीरसम्भवं दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये धृतादमृतमुत्पन्नं देवानां तृप्तिकारणं ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम् एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहं गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वशी भगवान् विष्णुः पश्चाद्धावति नित्यशः गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरा लोके त्वत्सेवाव्रतिनश्यते तिरोदतो यशम्भूता या पुरामृतमन्थने पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः नन्दा सुभद्रा सुरभिः सुशीला बहुला इति एता लोकोपकाराय देवानां तर्पणाय च जमदग्नि भरद्वाज वसिष्ठाशितगौतमः जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां षडङ्गानि पवित्राणि संशुद्धिकरणानि च गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः तत्रास्ते पञ्चहस्ता श्रीः श्रीवृक्षस्तेन च स्मृतः बीजान्युत्पल्लपद्मानां पुनर्जातानि गोमयात् गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका गोमूत्राद् गुग्लुर्जातः सुगन्धिः प्रियदर्शनः आहारः सर्वदेवानां शिवस्य च विशेषतः यद्बीजं जगतः किञ्चित् तद्ज्ञेयं क्षीरसम्भवं दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये धृतादमृतमुत्पन्नं देवानां तृप्तिकारणं ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम् एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोर्सेवा
गौर्सेवा परमा गतिः। गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः। गोपालो भगवास्तत्र मुदा वसति नित्यशः। गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः। गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम्। गां विना नहि मे शान्तिर्भवेद्यहि परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति। अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन। यद्वशी भगवान् विष्णुः पश्चाद्धावति नित्यशः। गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं। धन्याश्च ते नरा लोके त्वत्सेवाव्रतिनश्यते। तिरोदतो यशम्भूता या पुरामृतमन्थने। पञ्चगावः शुभा पार्थ पञ्चलोकस्य मातरः। नन्दा सुभद्रा सुरभिः सुशीला बहुला इति। एता लोकोपकाराय देवानां तर्पणाय च। जमदग्नि भरद्वाज वसिष्ठाश्रितगौतमः। जगृहुः कामदा पञ्च गावो दत्तासुरैस्ततः। गोमयं रोचनामूत्रं क्षीरां दधिधृतं गवां। षडङ्गानि पवित्राणि संशुद्धिकरणानि च। गोमयादुत्थितः श्रीमान् बिल्ववृक्षा शिवप्रियः। तत्रास्ते पञ्चहस्ताश्रीः श्रीवृक्षस्तेन च स्मृतः। बीजान्युत्पल्लपद्मानां पुनर्जातानि गोमयात्। गोरोचना च माङ्गल्या पवित्रा सर्वसाधिका। गोमूत्राद् गुग्लुर्जातः सुगन्धिः प्रियदर्शनः। आहारः सर्वदेवानां शिवस्य च विशेषतः। यद्बीजं जगतः किञ्चित् तद्गेयं क्षीरसम्भवम्। दधिजातानि सर्वाणि मङ्गलान्यार्थसिद्धये। धृतादमृतमुत्पन्नं देवानां तृप्तिकारणम्। ब्राह्मणस्यैव गावस्य कुलमेकं द्विधा कृतम्। एकत्र मन्त्रास्ते तिष्ठन्ति हरिरन्यत्र तिष्ठति। गोषु यज्ञा प्रवर्तन्ते गोषु देवा प्रतिष्ठिताः। गोषु वेदा समुत्कीर्णा षड्सङ्गपदक्रमाः। अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम्। एषा परम्परा भव्या दुर्लभा सुरभिं विना। प्रत्यक्षदेवता गावो वै लोकमातरः। तस्मादर्चत्तमा एता रक्षणीयाः प्रयत्नतः। गोदानं च परं दानं गोधनं च परं धनं। गोभक्तिः परमा सिद्धिर्गोर्सेवा परमा गतिः। गावो यत्र हि पूज्यन्ते पाल्यन्ते चैव यत्नतः। गोपालो भगवास्तत्र मुदा वसति नित्यशः। गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठितः। गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम्। गां विना नहि मे शान्तिर्भवेद्यहि परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति। अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन। यद्वशी भगवान् विष्णुः पश्चाद्धावति नित्यशः। गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं। धन्याश्च ते नरा लोके त्वत्सेवाव्रतिनश्यते।